सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करम्। मूकपञ्चशती पादारविन्दशतकम्। महिम्नः पन्तानं मदनपरिपन्ति प्रणयिने प्रभुर्निर्णेतुं ते भवति यतमानोऽपि कथमः। तथापि श्रीकाञ्ची विहृतिरसिके कोऽपि मनसः विपाकस्त्वत्पाद स्तुतिविदिषु जल्पा कयति मां। गलग्राही पौरन्दरपुरवणि पल्लवरुचां धृतप्रातं यानाम् अरुणमहसाम् आदिमगुरुः। समिन्दे बन्दूक स्तबकसहयुद्ध्वा दिशि प्रसर्पन् कामाक्ष्याः चरणकिरणानाम् अरुणिमा। मराळीनां यानाभ्यसनकलना मूलगुरवे दरिद्राणां त्राण व्यतिकरसुरो ध्यानतरवे। तमस्काण्डप्रौढी प्रकटनतिरस्कारपटवे जनोऽयं कामाक्ष्याः चरणनलिनाय स्पृहयते। वहन्ति सैन्दूरीं सरणिमवनम्र अमरपुरी पुरन्द्री सीमन्ते कविकमलबालार्क सुषमा। त्रयी सीमन्तिन्याः स्तनतटनिचोलारुणपटी विभान्ति कामाक्ष्याः पदनलिनकान्तिर्विजयते। प्रणम्री भूतस्य प्रणयकलहत्रस्तमनसः स्मरारातेश्चूडावियति गृहमेधी हिमकरः। ययोः सान्ध्यां कान्तिं वहति सुषमाभिश्चरणयोः तयोर्मे कामाक्ष्या हृदयमपतन्द्रं विहरताम्। ययोः पीठायन्ते विबुधमुकुटीनां पटलिका ययोः सौदायन्ते स्वयमुदयबाजो बणितयः। ययोः दासायन्ते सरसिजब वाद्याश्चरणयोः तयोर्मे कामाक्ष्या दिनमनुवरी वर्तु हृदयम्। नयन्ति संकोचं सरसिजरुचं दिक्परिसरे सृजन्ति लौहित्यं नखकिरणचन्द्रार्ध खचिता कवीन्द्राणां हृत्कैरव विकसनोद्योगजननी स्फुरन्ति कामाक्ष्याः चरणरुचिसन्ध्या विजयते। विरावैर्माञ्जीरैः किमपि कथयन्तीव मधुरं पुरस्तादानम्रे पुरविजयिनी स्मेरवदने। वयस्येव प्रौढा शिथिलयति या प्रेमकलह प्ररोहं कामाक्ष्याः चरणयुगली सा विजयते।
सुपर्वस्त्रीलोलालक परिचितं षट्पदकुलैः स्फुरल्लाक्षारागं तरुणतरणी ज्योतिररुणैः भृतं कान्त्यम्बोभिः विसृमरमरन्दैः सरसिजैः विदत्ते कामाक्ष्याः चरणयुगलं बन्धुपदवीं रजः संसर्गेऽपि स्थितमरजसामेव हृदये परं रक्तत्वेन स्थितमपि विरक्तैक शरणम् अलभ्यं मन्दानां दददपि सदा मन्दगतितां विदत्ते कामाक्ष्याः चरणयुगमाश्चर्य लहरीं जटालामाञ्जीर स्फुरदरुणरत्नांशुनिकरैः निषीदन्ति मध्ये नखरुचिजरी गाङ्गपयसां जगत्त्राणं कर्तुं जननि मम कामाक्षि नियतं तपश्चर्यां दत्ते तव चरणपातोज युगली तुलाकोटिद्वन्द्व क्वणितबणिता भीतिवचसः विनम्रं कामाक्षी विसृमरमहः पाटलितयोः क्षणं विन्यासेन क्षपिततमसोर्मे ललितयोः पुनीयान्मूर्धानं पुरहरपुरन्द्री चरणयोः भवानि द्रुह्येतां भवनि बिडितेभ्यो मम मुहुः तमो व्यामोहेभ्यः तव जननि कामाक्षि चरणौ ययोर्लाक्षाबिन्दु स्फुरणधरणात् दूर्जटिजटा कुटीराशोणाङ्कं वहति वपुरेणाङ्क कलिका पवित्रीकुर्युर्नुः पदतलभुवः पाटलरुचः परागास्ते पाप प्रशमनदुरीणाः परशिवे कणं लब्धुं येषां निजशिरसि कामाक्षि विवशा बलन्तो व्यातन्वन्ति अहमहमिकां माधवमुखाः बलाकामालाभिः नखरुचिमयीभिः परिवृते विनम्रस्वर्णारी विकचकचकालाम्बुदकुले स्फुरन्तः कामाक्षी स्फुटदलितबन्दूकसुहृदः तटिल्ले कायन्ते तव चरणपादोज किरणाः सरागसद्वेष प्रसृमरसरोजे प्रतिदिनं निसर्गादाक्रामन् विबुधजनमूर्धान् मदिकम् कतङ्कारं मातः कथय पदपद्मस्तव सतां नतानां कामाक्षी प्रकटयति कैवल्य सरणिं जपालक्ष्मी शोणः जनितपरमज्ञाननलिनी विकासव्यासङ्गः विपलितजगज्जाड्य गरिमा मनः पूर्वाद्रिं मे
तिलकयतु कामाक्षि तरसा तमस्काण्डद्रोही तव चरणपातोज रमणः नमस्कुर्म प्रेङ्कन् मणिकटक नीलोत्पलमहः पयोदौरिङ्कद्भिः नखकिरणपेणैर्धवलिते स्फुटं कुर्वाणाय प्रबलचलदौर्वाणलशिका वितर्कं कामाक्ष्याः सततमरुणिम्ने चरणयोः शिवे पाशायेता मलगुणितमः कूपकुहरे दिनादीशायेतां मम हृदयपातोज विपिने नभो मासायेतां सरसकविता रीतिसरिते त्वदीयौ कामाक्षि प्रसृतकिरणौ देवि चरणौ निषक्तं श्रुत्यन्ते नयनमिव सद्वृत्तरुचिरैः समैर्जुष्टं शुद्धैः अधरमिव रम्यैर्द्विजगणैः शिवे वक्षो जन्म द्वितयमिव मुक्ताश्रितमुमे त्वदीयं कामाक्षि प्रणतशरणं नौमि चरणं नमस्यासं सज्जन् नमुचि परिपन्ति प्रणयिनी निसर्गप्रेङ्कोलत् कुरलकुलकालाहि शबले न कच्छाया दुग्धो दधिपयसि ते वैद्रुमरुचां प्रचारं कामाक्षि प्रचुरयति पादाब्ज सुषमां कदा दूरीकर्तुं कटुदुरितकाकोलजनितं महान्तं सन्तापं मदनपरिपन्ति प्रियतमे क्षणाते कामाक्षि त्रिभुवनपरितापहरणे पटीयां संलप्स्ये पदकमलसेवा मृतरसं ययो सान्द्यं रोचिः सततमरुणिम्ने स्पृहयते ययोश्चान्द्रीकान्तिः परिपतति दृष्ट्वा न करुचिं ययोः पाकोद्रेकं पिपटिषति भक्त्या किसलयं मृदिम्नः कामाक्ष्या मनसि चरणौ तौ तणुमहे जगन्नेदं नेदं परमिति परित्यज्य यतिभिः कुशाग्रीयस्वान्तैः कुशलदिशनैः शास्त्रसरणौ गवेष्यं कामाक्षि ध्रुवमकृतकाणां गिरिसुते गिरामैदं पर्यं तव चरणपद्मं विजयते कृतस्नानं शास्त्रम् अमृतसरसि कामाक्षि नितरां ददानं वैषद्यं कलितरसमानन्द सुदया अलङ्कारं भूमेः मुनिजनमनश्चिन्मयमः पयोदेहे अन्तस्तं तव चरणरत्नं मृगयते मनोगेहे मोहोद्भवति मिरपूर्णे मम मुहुः दरिद्राणि कुर्वन् दिनकरसहस्राणि किरणैः विदत्
तां कामाक्षी प्रसृमरतमो वञ्चनचनः क्षणार्धं सान्निध्यं चरणमणिदीपो जननि ते कवीनां चेतोवन्नकररुचि सम्पर्कि विबुध स्रवन्ति स्रोतोवत् पटुमुखरितं हंसकरवैः दिनारम्भ श्रीवन्नियतमरुणच्छायसुभगं मदन्तः कामाक्ष्याः स्फुरतु पदपङ्केरुहयुगं सदा किं सम्पर्कात् प्रकृतिकठिनैर्नाकिमुकुटैः तटैर्निहाराद्रेः अधिकमणुना योगिमनसा विबिन्ते सम्मोहं शिशिरयति भक्तानपि दृशा अदृश्यं कामाक्षी प्रकटयति ते पादयुगलम् पवित्राभ्यामम्ब प्रकृतिमृदुलाभ्यां तव शिवे पदाभ्यां कामाक्षी प्रसभमभिभूतैः सचकितैः प्रवालैरम्बोजैः अपि च वनवासव्रतदशाः सदैवारभ्यन्ते परिचरितनाना द्विजगणैः चिरादृश्या हंसैः कथमपि सदा हंससुलभं निरस्यन्ति जाड्यं नियतजडमध्यैक शरणम् अदोषव्यासङ्गा सततमपि दोषाप्तिमलिनं पयोजं कामाक्ष्याः परिहसति पादाब्ज युगली सुराणाम् आनन्द प्रबलनतया मण्डनतया न केन्दुज्योत्स्नाभिः विसृमरतमः कण्डनतया पयोजश्रीद्वेषः व्रतरततया त्वच्चरणयोः विलासः कामाक्षी प्रकटयति नैषा करदशा स्थितिं न कान्तीनां न करजनुषां पादनलिन छवीनां शोणिम्ना तव जननि कामाक्षि नमने लभन्ते मन्दार ग्रथितनवबन्धूककुसुम स्रजां सामीचीन्यं सुरपरपुरन्द्री कचबराः स्फुरन्मध्ये शुद्धे नखकिरणदुग्धाब्धिपयसा वहन्नब्जं चक्रं धरमपि चलेकात्मकतया श्रितो मात्स्यं रूपं श्रियमपि ददानो निरुपमा त्रिधामा कामाक्ष्याः पदनलिननामा विजयते नखश्रीसन्नद्ध स्तबकनिचितस्वैश्च किरणैः पिशङ्गैः कामाक्षी प्रकटितलसत्पल्लवरुचिः सतां गम्यशङ्के सकलफलदाता सुरतरुः त्वदीयः पादोऽयं तुहिनगिरिराजन्यतनये वषट्कुर्वन्माञ्जीरज कलकलैः कर्मलहरी हवींषि प्रौदण्डं ज्वलति परम ज्ञानदहने
महीयान् कामाक्षी स्फुटमहसि जोहोति सुधिया मनोवेद्यां मातः तव चरणयज्वा गिरिसुते महामन्त्रं किञ्चिन् मणिकटकनादैर्मृदुजपन् क्षिपन् दिक्षु स्वच्छं नखरुचिमयं भास्मणरजः नतानां कामाक्षी प्रकृतिपटुरुच्चाट्य ममता पिशाचीं पादोऽयं प्रकटयति ते मान्त्रिकदशाम् उदीते बोधेन्दौ तमसि नितरां जग्मुषि दशां दरिद्रां कामाक्षी प्रकटमनुरागं विदधति सितेन्नाचाद्याङ्गं नखरुचिपटे नाङ्घ्रियुगळे पुरन्द्री ते मातः स्वयमभिसरत्येव हृदयं दिनारम्भः सम्पन् नलिनविपिनानामभिनवो विकासो वासन्तः सुखविपिकलोकस्य नियतः प्रदोषः कामाक्षी प्रकटपरमज्ञानशशिनः चकास्ति त्वत्पाद स्मरणमहिमा शैलतनये धृतच्छायं नित्यं सरसिरुहमैत्री परिचितं निदानं दीप्तीनां निखिलजगतां बोधजनकं मुमुक्षूणां मार्ग प्रतनपटु कामाक्षि पदवीं पदं ते पादङ्गीं परिकलयते पर्वतसुते शनैस्तीर्त्वा मोहाम्बुधिम् अथ समारोढुमनसः क्रमात् कैवल्याख्यं सुकृतिसुलभां सौदवलभीं लभन्ते निःश्रेणीम् इव झटिति कामाक्षि चरणं पुरश्चर्याभिस्ते पुरमतनसीमन्ति जनाः प्रचण्डार्तिक्षोभ प्रमतनकृते प्रातिबसरी प्रवाहप्रोद्दण्डी करणजलदाय प्रणमतां प्रदीपाय प्रौढे भवतमसि कामाक्षि चरण प्रसादोन्मुख्याय स्पृहयति जनोऽयं जननि ते मरुद्भिः संसेव्या सततमपि चाञ्चल्यरहिता सदारुण्यं यान्ति परिणति दरिद्रान् शुषमा गुणोत्कर्षान् माञ्जीरज कलकलैः तर्जनपटुः प्रवालं कामाक्ष्याः परिहसति पादाब्ज युगली जगद्रक्षा दक्षा जलजरुचि शिक्षा पटुतरा सुरैर्नम्या रम्या सततमभिगम्या बुधजनैः द्वयी लीला लोला श्रुतिषु सुरपालादिमुकुटी तटी सीमादामा तव जननि कामाक्षि पदयोः गिरां दूरौ चोरौ जडिमतिमिराणां कृतजगत् परित्राणौ शोणौ मुनिहृदयलीलैक निपुणौ नके स्मेरौ सारौ निगमवचसां खण्डितभव ग्रहोन्मादौ पादौ तव जननि कामाक्षि कलये
अविश्रान्तं पङ्कं यदपि कलयन् यावकमयं निरस्यन् कामाक्षी प्रणमनजुषां पङ्कमखिलं तुलाकोटिद्वन्द्वं दददपि च गच्छन्नतुलतां गिरां मार्गं पादः गिरिवरसुते लङ्घयति ते प्रवालं सव्रीलं विपिनविवरे वेपयति या स्फुरल्लीलं बालातपम् अधिकबालं वदति या रुचिं सान्द्यां वन्द्यां विरचयति या वर्धयतु सा शिवं मे कामाक्ष्याः पदनलिनपाटल्य लहरी किरञ्ज्योत्स्नारीतिं नकमुकरुचा हंसमनसां वितन्वाणः प्रीतिं विकचतरुणां बोरुहरुचिः प्रकाशश्रीपादः तव जननि कामाक्षि तनुते शरत्कालप्रौढिं शशिशकलचूड प्रियतमे नकाङ्कूरस्मेर द्युतिविमलगङ्गाम्बसि सुखं कृतस्नानं ज्ञानामृतम् अमलमास्वाद्य नियतम् उदञ्चन्मञ्जीर स्फुरणमणिदीपे मम मनः मनोज्ञे कामाक्ष्याः चरणमणिहर्म्ये विहरतां भवाम्बोधौ नौकां जडिमविपिने पावकशिखा प्रणम्येन्द्रादीनाम् अधिमुकुटमुत्तंस कलिकां जगत्तापे ज्योत्स्नाम् अकृतकवचः पञ्जरपुटे शुकस्त्रीं कामाक्ष्या मनसि कलये पादयुगले परात्मप्राकाश्य प्रतिफलनचुञ्चुप्रणमतां मनोज्ञस्त्वत्पादः मणिमुकुरमुद्रां कलयते यदीयां कामाक्षी प्रकृतिमसृणा शोधकदशां विधातुं चेष्टन्ते बलरिपुवदूटी कचबराः अविश्रान्तं तिष्ठन् अकृतकवचः कन्दरपुटी कुटीरान्तः प्रौढं नखरुचिसटालीं प्रकटयन् प्रचण्डं खण्डत्वं नयतु मम कामाक्षि तरसा तमोवेतण्डेन्द्रं तव चरणकण्ठीर वपतिः पुरस्तात् कामाक्षी प्रचुररसमाकण्डलपुरी पुरन्द्रीणां लास्यं तव ललितमालोक्य शनकैः नखश्रीभिस्मेरा बहुवितनुते नूपुररवैः चमत्कृत्याशङ्के चरणयुगले चाटुरचनाः सरोजं निन्दन्ति नखकिरणकर्पूरशिशिरा निषिक्तामारारेः मुकुटशशिरेखा हिमजलैः स्फुरन्ति कामाक्षी स्फुटरुचिमये पल्लवचये तवादत्ते मैत्रीं पथिकसुदृशा पादयुगली नतानां सम्पत्तेः
अनवरतमाकर्षणजपः प्ररोहत्संसार प्रसरगरिमस्तम्भनजपः त्वदीयः कामाक्षि स्मरहरमणो मोहनजपः पटीयान्नः पायात् पदनलिनमञ्जीर निनदः वितन्वीतानाते मम शिरसि कामाक्षि कृपया पदाम्बोजन्यासं पशुपरिबृढ प्राणदयिते पिबन्तो यन्मुद्रां प्रकटमुपकम्पा परिसरं दृशानानन्द्यन्ते नलिनभवनारायण मुखाः प्रणामोद्यद्बृन्दारक मुकुटमन्दारकलिका विलोलल्लोलम्ब प्रकरमयधूम प्रचुरिमा प्रदीप्तः पादाब्ज द्युतिवितति पाटल्यलहरी कृशाणुः कामाक्ष्या मम दहतु संसार विपिनम् वलक्ष श्रीऋक्षाधिप शिशुसदृक्षैस्तवनकैः जिगृक्षुर्दक्षत्वं सरसिरुहभिक्षुत्वकरणे क्षणान्मे कामाक्षि क्षपितभव संक्षोभगरिमा वचो वैचक्षण्यं चरणयुगली पक्ष्मलयतात् समन्तात् कामाक्षि क्षततिमिरसन्तानसुभगान् अनन्ताभिर्भाभिः दिनमणुदिगन्तान् विरचयन् अहन्ताया हन्ता मम जडिमदन्तावलहरिः विबिन्तां सन्तापं तव चरणचिन्ता मणिरसौ ददानो भास्वत्ताम् अमृतनिलयो लोहितवपुः विनम्राणां सौम्यः गुरुरपि कवित्वं च कलयन् गतौ मन्दो गङ्गाधरमहिषी कामाक्षि भजतां तमः केतुर्मातः तव चरणपद्मो विजयते नयन्तीं दासत्वं नलिनभवमुख्यान् असुलभ प्रदानादीनानान् अमरतरुदौर्भाग्य जननीं जगज्जन्मक्षेम क्षयविदिषु कामाक्षि पदयोः दुरीणामीष्टे कः तव बणितुमाहो पुरुषिकां जनोऽयं सन्तप्तः जननि भव चण्डांशु किरणैः अलब्धैकं शीतं कणमपि परज्ञान पयसः तमो मार्गे पान्तः तव झटिति कामाक्षि शिशिरां पदाम्बोजच्छायां परमशिवजाये मृगयते जयत्यम्ब श्रीमन्नखकिरणचीनां शुकमयं वितानं बिभ्राणे सुरमुकुटसङ्घट्टम शृणे निजारुण्यक्षौमाः तरणवति कामाक्षि सुलभा बुधैः संविन्नारी तव चरणमाणिक्य भवने प्रतीमः कामाक्षि स्फुरित तरुणादित्यकिरण श्रियो मूलद्रव्यं तव चरणमदीन्द्र तनये
सुरेन्द्राशाम् आपूरयति यदसौ द्वान्तमखिलम् दुनीते दिग्भागान् अपि च महसा पाटलयते महाभाष्यव्याख्या पटुशयनम् आरोपयति वा स्मरव्यापारेष्ट्या पिशुननिटिलं कारयति वा द्विरेपाणामध्यासयति सततं वादि वसतिम् प्रणम्रान् कामाक्ष्याः पदनलिनमाहात्म्य गरिमा विवेकाम्बस्रोतः स्नपनपरिपाटी शिशिरिते समीभूते शास्त्र स्मरणहलसङ्कर्षण वशात् सतां चेतक्षेत्रे वपति तव कामाक्षि चरणः महासंवित्सस्य प्रकरवरबीजं गिरिसुते ददानो मन्दार स्तबकपरिपाटीं न करुचा वहन्दीप्तां शोणाङ्गुली पटलचाम्पेय कलिकाम् अशोकोल्लासं नः प्रचुरयतु कामाक्षि चरणः विकासी वासन्तः समय इव ते शर्वदयिते न कांशु प्राचुर्य प्रसृमरमरा लालिधवलः स्फुरन्मञ्जीरोद्यन् मरकतमः शैव लयुतः भवत्याः कामाक्षी स्फुटचरणपाटल्यकपटः न दशोणाभिक्यः नगपतितनूजे विजयते दुनानं पङ्कौगं परमसुलभं कण्टककुलैः विकासव्यासङ्गं विददद पराधीनम् अनिशम् न केन्दुज्योत्स्नाभिः विशदरुचि कामाक्षि नितराम् असामान्यं मन्ये सरसिजमिदं ते पदयुगम् करीन्द्राय द्रुह्यति अलसगति लीलासु विमलैः पयोजैर्मात्सर्यं प्रकटयति कामं कलयते पदाम्बोजद्वन्द्वं तव तदपि कामाक्षि हृदयं मुनीनां शान्तानां कथमनिशमस्मै स्पृहयते निरस्ता शोणिम्ना चरणकिरणानां तव शिवे समिन्दाना सन्ध्यारुचिः अचलराजन्य तनये असामर्थ्यादेनं परिभवितुमेतत्समरुचां सरोजानां जाने मुकुलयति शोभां प्रतिदिनम् उपादिक्षद्राक्ष्यं तव चरणनामा गुरुरसौ मरालानां शङ्के मसृणगतिलालित्य सरणौ अतस्ते निस्तन्द्रं नियतममुना सख्यपदवीं प्रपन्नं पादोजं प्रतिददति कामाक्षि कुतुकम् ददानैः संसर्गं प्रकृतिमलिनैः षट्पदकुलैः द्विजादिशश्लाघा विदिषु विददद्भिर्मुकुलताम् रजोमिश्रैः पद्मैः नियतमपि कामाक्षि पदयोः विरोधस्ते युक्तः विषमशरवैरि प्रियतमे कवित्व
त्वश्रीमिश्री करणनिपुणौ रक्षणचनौ विपन्नानां श्रीमन्नलिनमसृणौ शोणकिरणौ मुनीन्द्राणाम् अन्तःकरणशरणौ मन्दसरणौ मनोज्ञौ कामाक्ष्या दुरितहरणौ नौमि चरणौ परस्मात् सर्वस्मात् अपि च परयोर्मुक्तिकरयोः नखश्रीभिर्ज्योत्स्ना कलिततुलयोस्ताम्रतलयोः निलीये कामाक्ष्या निगमनुतयोर्नाकिनतयोः निरस्तप्रोन्मीलन् नलिनमदयो रेवपदयोः स्वभावादन्योन्यं किसलयमपीदं तव पदं मृदिम्ना शोणिम्ना भगवति ददाते सदृशतां वने पूर्वस्ये च सततमवने किं तु जगतां परस्येत्तं वेदः स्फुरति हृदि कामाक्षि सुधियां कथं वाचालोऽपि प्रकटमणिमञ्जीर निनदैः सदैवानन्दार्द्रान् विरचयति वाचं यमजनान् प्रकृत्या तेषोण चविरपि च कामाक्षि चरणः मनीषा नैर्मल्यं कथमिव नृणां मांसलयते चलतृष्णा वीची परिचलनपर्याकुलतया मुहुर्भ्रान्तस्तान्तः परमशिव वामाक्षि परवान् तितेषु कामाक्षि प्रचुरतर कर्माम्बुदिममुं कदाहं लप्स्येते चरणमणिसेतुं गिरिसुते विशुष्यन्त्यां प्रज्ञा सरिति दुरितग्रीष्मसमय प्रभावेन क्षीणे सति मम मनः केकिनिषु च त्वदीयः कामाक्षि स्फुरितचरणाम्बोधमहिमा नभो मासाटोपं नगपतिसुते किं न कुरुते विनम्राणां चेतो भवनबलभीसीम्नि चरण प्रदीपे प्राकाश्यं ददति तव निर्धूत तमसि असीमा कामाक्षि स्वयमलघु दुष्कर्मलहरी विगूर्णन्ति शान्तिं शलभपरिपाटीव भजते विराजन्ति शुक्तिः नखकिरणमुक्ता मणिततेः विपत्पातो राशौ तरिरपि नराणां प्रणमतां त्वदीयः कामाक्षि ध्रुवमलघुवह्निर्भववने मुनीनां ज्ञानाग्नेः अरणिरयमङ्गिर्विजयते समस्तैः संसेव्यः सततमपि कामाक्षि विबुधैः स्तुतो गन्धर्वस्त्री सुललितविपञ्ची कलरवैः भवत्या बिन्दाणो भवगिरिकुलं जृम्बिततमो बलद्रोही मातः चरणपुरुहूतो विजयते वसन्तं भक्तानाम् अपि मनसि नित्यं परिलसत् गणच्छायापूर्णं शुचिमपि नृणां तापशमनं न केन्दुज्योत्स्नाभिः शिशिरमपि पद्मोदयकरं
नमामः कामाक्ष्याः चरणमधिकाश्चर्यकरणम् कवीन्द्राणां नाना बणितिगुणचित्रीकृतवचः प्रपञ्चव्यापार प्रकटनकला कौशलनिधिः अधः कुर्वन्नब्जं सनकभृगुमुख्यैर्मुनिजनैः नमस्य कामाक्ष्याः चरणपरमेष्टि विजयते भवत्याः कामाक्षी स्फुरितपदपङ्केरुहभुवां परागाणां पूरैः परिहृतकलङ्कव्यतिकरैः नतानामामृष्टे हृदयमुकुरे निर्मलरुचि प्रसन्ने निःशेषं प्रतिफलति विश्वं गिरिसुते तव त्रस्तं पादात् किसलयमरण्यान्तरमगात् परं रेखारूपं कमलममुमेवाश्रितमभूत् जितानां कामाक्षी द्वितयमपि युक्तं परिभवे विदेशे वासो वा शरणगमनं वा निजरिपोः गृहीत्वा यातार्थ्यं निगमवचसां देशिककृपा कटाक्षार्कज्योतिः शमितममता बन्धतमसः यतन्ते कामाक्षी प्रतिदिवसमन्तर्द्रढयितुं त्वदीयं पादाब्जं सुकृतपरिपाकेन सुजनाः जडानाम् अप्यम्ब स्मरणसमये त्वच्चरणयोः भ्रमन्मन्तक्ष्मा गुमगुमितसिन्धु प्रतिभटाः प्रसन्नाः कामाक्षी प्रसभमदरस्पन्दनकराः भवन्ति स्वच्छन्दं प्रकृतिपरिपक्का बणितयः वहन्नप्यश्रान्तं मधुरनिनदं हंसकमसौ तमेवादः कर्तुं किमिव यतते केलिगमने भवस्यैवानन्दं विदददपि कामाक्षि चरणः भवत्यास्तद्रोहं भगवति किमेवं वितनुते यदत्यन्तं ताम्यति अलसगति वार्तास्वपि शिवे तदेतत् कामाक्षी प्रकृतिमृदुलं ते पदयुगं किरीटैः सङ्घट्टं कथमिव सुरौघस्य सहते मुनीन्द्राणामास्ते मनसि च कथं सूचिनिशिते मनोरङ्गे मत्के विबुधजनसम्मोदजननी सरागव्यासङ्गं सरसमृदुसञ्चार सुभगा मनोज्ञा कामाक्षी प्रकटयतु लास्यप्रकरणं रणन्मञ्जीराते चरणयुगले नर्तकवधूः परिष्कुर्वन्मातः पशुपतिकपर्दं चरणराट् पराचां हृत्पद्मं परमबणितीनां च मकुटं भवाक्ये पातोदौ परिहरतु कामाक्षि ममता पराधीनत्वं मे परिमुषितपातोज महिमा
प्रसूनैः सम्पर्कात् अमरतरुणी कुन्तलभवैः अभीष्टानां दानात् अनिशमपि कामाक्षि नमताम् स्वसङ्गात् कङ्केली प्रसवजनकत्वेन च शिवे त्रिधा दत्ते वार्तां सुरभिरिति पादो गिरिसुते महामोहस्तेन व्यतिकरभयात् पालयति यो विनिक्षिप्तं स्वस्मिन् निजजनमनोरत्नमनिशम् सरागस्योद्रेकात् सततमपि कामाक्षि तरसा किमेवं पादोऽसौ किसलयरुचिं चोरयति ते सदा स्वादुङ्कारं विषयलहरीशालिकनिकां समास्वाद्य श्रान्तं हृदयशुकपोतं जननि मे कृपाजाले पाले क्षणमहिषि कामाक्षिरभसात् गृहीत्वा रुन्दिताः तव पदयुगी पञ्जरपुटे दुणाणं कामाक्षि स्मरणलवमात्रेण जडिम ज्वरप्रौढिं गूढ स्थितिनिगम्नै कुञ्जकुहरे अलभ्यं सर्वेषां कतिचन लभन्ते सुकृतिनः चिरादन्विष्यन्तः स्तव चरणसिद्धौषधमिदम् रणन्मञ्जीराभ्यां ललितगमनाभ्यां सुकृतिनां मनोवास्तव्याभ्यां मतिततिमिराभ्यां नकरुचा निदेयाभ्यां पत्या निजशिरसि कामाक्षि सततं नमस्ते पादाभ्यां नलिनमृदुलाभ्यां गिरिसुते सुरागे राकेन्दु प्रतिनिधिमुखे पर्वतसुते चिराल्लभ्ये भक्त्या शमदनजनानां परिषदा मनोभृङ्गे मत्कः पदकमलयुग्मे जननि ते प्रकामं कामाक्षि त्रिपुरहर वामाक्षि रमतां शिवे संविद् रूपे शशिशकलचूडप्रियतमे शनैर्गत्या गत्या जितसुरवरेबे गिरिसुते यतन्ते सन्तस्ते चरणनलिनालाणयुगले सदा बद्धं चित्त प्रमदकरियूतं दृढतरं यशस्सूते मातः मधुरकवितां पक्ष्मलयते श्रियं दत्ते चित्ते कमपि परिपाकं प्रतयते सतां पाशग्रन्थिं शिथिलयति किं किं न कुरुते प्रपन्ने कामाक्ष्याः प्रणति परिपाटी चरणयोः मनीषां माहेन्द्रीं ककुभमिव ते कामपि दशां प्रदत्ते कामाक्ष्याः चरणतरुणा दित्यकिरणः यदीये सम्पर्के धृतरसमरन्दा कवयतां परिपाकं दत्ते परिमलवती सूक्तिनलिनी पुरा मारारातिः पुरमजयदम्बस्तव शतैः प्रसन्नायां सत्यां त्वयि तु हि न शैलेन्द्र तनये अतस्ते
ते कामाक्षी स्फुरतु तरसा कालसमये समायाते मातः मम मनसि पादाब्ज युगलम् पदद्वन्द्वं मन्दं गतिषु निवसन्तं हृदि सतां गिरामन्ते भ्रान्तं कृतिकरहितानां परिबृढे जनानामानन्दं जननि जनयन्तं प्रणमतां त्वदीयं कामाक्षी प्रतिदिनमहं नौमि विमलम् इदं यः कामाक्ष्याः चरणनलिनस्तोत्रशतकं जपेन्नित्यं भक्त्या निखिलजगदाह्लादजनकम् स विश्वेषां वन्द्यः सकलकविलोकैकतिलकः चिरं भुक्त्वा भोगान् परिणमति चिद्रूप कलया इति पादारविन्दशतकं सम्पूर्णम्। श्रीगुरुभ्यो नमः।